पुष्पवान् प्रजावान् वसमान् भवति ययेवं वेद योपामायतनं वेद आयतनवान् भवति नमो राजपदये नमो गणपतये नमः प्रमदपदये नमः श्रेयस्वरूपोदाय गन्धाय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः मंगलमूर्ति महागणपतये नमः नानाविधे वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि ओम अग्निमेले पुरोहितं यज्ञस्य देवमृत्युजम् होतामहारं रत्नधातमम् हरिः ओम् युगे त्वोद्येत्वा वाजवस्तदेवावश्यविदा प्रार्पयतु श्रेष्ठतमाय कर्मणे हरिः ओम् अज्ञायागिरीतये गृहाणो हव्यदातये निहोदा सत्यपरिषि हरिः ओम् सन्नो देवीरभिष्टयापो भवन्तु रीतये संयोरभिश्रवन्तु नः हरिः ओम् गणानाहं त्वा गणानाहं त्वा गणपतिं त्वा गणानाहं त्वा गणपतिं त्वा गणपतिं हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिं हवामहे गणपतिं हवामहे कविं हवामहे गणपतिं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं हवामहे कविं कवीनां कविं हवामहे कवीनामुपमस्रवस्तमं कवीनां कवीनामुपमस्रवस्तमम्